श्रीवल्लभेति वरदेति दयापरेति भक्तप्रियेति भवलुण्ठनकोविदेति नाथेति नागशयनेति जगन्निवासे त्यालापनं प्रतिपदं कुरु मे मुकुन्द जयतु जयतु देवो देवकीनन्दनोऽयम् जयतु जयतु कृष्णो वृष्णिवंशप्रदीपः जयतु जयतु मेघश्यामलः कोमलाङ्गो जयतु जयतु पृथ्वीभारनाशो मुकुन्दः मुकुन्दमूर्ध्ना प्रणिपत्य याचे भवन्तमेकान्तमियन्तमर्थम् अविस्मृतिस्त्वच्चरणारविन्दे भवे भवे मेस्तु भवत्प्रसादात् नाहं वन्दे तव चरणयोर्द्वन्द्वमद्वन्द्वहेतोः कुम्भीपाकं गुरुमपि हरे नारकन्नापनेतुम् रम्या रामामृतनुलतानन्दनेनापि रन्तुम् भावे भावे हृदयभवने भावयेयं भवन्तम् नास्थाधर्मेण वसुनिचयेनैव कामोपभोगे यद्यद्भव्यं भवतु भगवन् पूर्वकर्मानुरूपम् एतत्प्रार्थ्यं मम बहुमतं जन्मजन्मान्तरेऽपि त्वत्पादाम्भोरुहयुगगता निश्चला भक्तिरस्तु दिवि वा भुवि वा ममास्तु वासो नरके वा नरकान्तकप्रकामम् अवधीरितशारदारविन्दौ चरणौ ते मरणेऽपि चिन्तयामि कृष्णत्वदीयपदपङ्कजपञ्जरान्त मद्यैव मे विशतु मानसराजहंसः प्राणप्रयाणसमये कफवातपित्तैः कण्ठावरोधनविधौ स्मरणं कुतस्ते चिन्तयामि हरिमेव सन्ततं मन्दमन्दहसिताननाम्बुजं नन्दगोपतनयं परात्परं नारदादिमुनिबृन्दवन्दितं करचरणसरोजे कान्तिमन्नेत्रमीने श्रममुषिभुजवीचिव्याकुले गाधमार्गे हरिसरसि विगाह्यापीयतेजो जलौघम् भवमरुपरिखिन्नः खेदमद्य त्यजामि सरसिजनयने सशङ्खचक्रे मुरभिरिमा विरमस्वचित्तरन्तुं सुखतरमपरन्न जातु जाने हरिचरणस्मरणामृतेन तुल्यम् माभिर्मन्दमनो विचिन्त्य बहुधा यामीश्चिरं यातनाः नामीनः प्रभवन्ति पापरिपवस्वामी ननु श्रीधरः आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व नारायणम् लोकस्य व्यसनापनोदनकरो दासस्य किन्न क्षमः भवजलधिगतानां द्वन्द्ववाताहतानां सुतदुहितृकलत्रत्राणभारार्दितानां विषमविषयतो ये मज्जतामप्लवानां भवतु शरणमेको विष्णुपोतो नराणां भवजलधिमगाधन् दुस्तरन्निस्तरेयम् कथमहमिति चेतो मास्मगाः कातरत्वं सरसिजदृशि देवे तावकी भक्तिरेका नरकभिदिनिषण्णा तारयिष्यत्यवश्यम् तृष्णातो ये मदनपवनोद्धूतमोहोर्मिमाले दारावर्ते तनयसहजग्राहसङ्घाकुले च संसाराख्ये महति जलधौ मज्जतान्नस्त्रिधामन् पादाम्भोजे वरद भवतो भक्तिनावं प्रयच्छ माद्राक्षं क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे माश्रौषं श्राव्यबन्धं तव चरितमपास्यान्यदाख्यानजातम् मा स्मार्षं माधव त्वामपि भुवनपते चेतसापन्हुवाना मा भूवन् त्वत्सपर्याव्यतिकररहितो जन्मजन्मान्तरेऽपि जिह्वे कीर्तय केशवं मुररिपुञ्चेतो भज श्रीधरम् पाणिद्वन्द्वसमर्चयाच्युतकथाः श्रोत्रद्वयत्वं शृणु कृष्णं लोकय लोचनद्वयहरेर्गच्छाङ्घ्रियुग्मालयम् जिघ्रघ्राणमुकुन्दपादतुलसीं मूर्धन्नमाधोक्षजम् हे लोकाः शृणुत प्रसूतिमरणव्याधेश्चिकित्सामिमाम्
योगज्ञाः समुदाहरन्ति मुनयो यां याज्ञवल्क्यादयः अन्तर्ज्योतिरमेयमेकममृतं कृष्णाख्यमापीयताम् तत्पीतं परमौषधं वितनुते निर्वाणमात्यन्तिकम् हे मर्त्याः परमं हितं शृणुतवो वक्ष्यामि संक्षेपतः संसारार्णवमापदूर्मि बहुलं सम्यक् प्रविश्य स्थिताः नानाज्ञानमपास्य चेतसि नमो नारायणायेत्यमुम् मन्त्रं सप्रणवं प्रणामसहितं प्रावर्तयध्वं मुहुः पृथ्वीरेणुरणुः पयांसि कणिकाः फल्गुस्फुलिङ्गो लघु तेजो निःश्वसनं मरुत्तनुतरं रन्ध्रं सुसूक्ष्मन्नभः क्षुद्रारुद्भिता महप्रभृतयः कीटाः समस्ताः सुराः दृष्टे यत्र स तावको विजयते भूमावधूतावधिः बद्धेनाञ्जलिना नतेन शिरसा गात्रैः सरोमोद्गमैः कण्ठेन स्वरगद्गदेन नयनेनोद्गीर्णबाष्पाम्बुना नित्यं त्वच्चरणारविन्दयुगलध्यानामृतास्वादिना मस्माकं सरसीरुहाक्ष सततं सम्पद्यताञ्जीवितम् हे गोपालक हे कृपाजलनिधे हे सिन्धुकन्यापते हे कंसान्तक हे गजेन्द्रकरुणापारीण हे माधव हे रामानुज हे जगत्त्रयगुरो हे पुण्डरीकाक्ष माम् हे गोपीजननाथ पालय परञ्जानामि न त्वां विना भक्तापाय भुजङ्गगारुडमणिस्त्रैलोक्यरक्षामणिः गोपीलोचनचातकाम्बुदमणिः सौन्दर्यमुद्रामणिः यः कान्तामणिरुक्मिणी घनकुचद्वन्द्वैकभूषामणिः श्रेयो देवशिखामणिर्दिशतु नो गोपालचूडामणिः शत्रुच्छेदैकमन्त्रं सकलमुपनिषद्वाक्यसम्पूज्यमन्त्रम् संसारोत्तारमन्त्रं समुपचिततमः सङ्घनिर्याणमन्त्रम् सर्वैश्वर्यैकमन्त्रं व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् जिह्वे श्रीकृष्णमन्त्रं जप जप सततं जन्मसाफल्यमन्त्रम् व्यामोहप्रशमौषधं मुनिमनोवृत्तिप्रवृत्त्यौषधम् दैत्येन्द्रार्तिकरौषधं त्रिभुवनी सञ्जीवनैकौषधम् भक्तात्यन्तहितौषधं भवभयप्रध्वंसनैकौषधम् श्रेयःप्राप्तिकरौषधं पिब मनः श्रीकृष्णदिव्यौषधम् आम्नायाभ्यसनान्यरण्यरुदितं वेदव्रतान्यन्वहम् मेदश्छेदफलानि पूर्तविधयः सर्वे हुतं भस्मनि तीर्थानामवगाहनानि च गजस्नानं विना यत्पद द्वन्द्वाम्भोरुहसंस्मृतिर्विजयते देवः स नारायणः श्रीमन्नामप्रोच्य नारायणाख्यं केन प्रापुर्वाञ्छितं पापिनोऽपि हानः पूर्वं वाक्प्रवृत्ता न तस्मिन् तेन प्राप्तं गर्भवासादिदुःखं मज्जन्मनः फलमिदं मधुकैटभारे मत्प्रार्थनीयमदनुग्रह एष एव त्वद्भृत्यभृत्यपरिचारकभृत्यभृत्य भृत्यस्य भृत्य इति मां स्मरलोकनाथ नाथे नः पुरुषोत्तमे त्रिजगतामेकाधिपे चेतसा सेव्ये स्वस्य पदस्य दातरि सुरे नारायणे तिष्ठति यं कञ्चित् पुरुषाधमं कतिपयग्रामेशमल्पार्थदम् सेवायै मृगयामहे नरमहो मूकावराका वयम् मदनपरिहरस्थितिं मदीये मनसि मुकुन्दपदारविन्दधाम्नि हरनयनकृशानुना कृशोऽसि स्मरसि न चक्रपराक्रमं मुरारेः तत्त्वं ब्रुवाणानि परं परस्मा मधुक्षरन्तीव सतां फलानि प्रावर्तय प्राञ्जलिरस्मि जिह्वे नामानि नारायणगोचराणि इदं शरीरं परिणामपेशलं पतत्यवश्यं श्लथसन्धिजर्जरम् किमौषधैः क्लिश्यसि मूढदुर्मते निरामयं कृष्णरसायनं पिब
दारावाराकरवरसुता ते तनूजो विरिञ्चिः तोतावेदस्तव सुरगणो भृत्यवर्गः प्रसादः मुक्तिर्माया जगदविकलन्तावकी देवकी ते मातामित्रं बलरिपुसुतस्त्वय्यतोऽन्यन्न जाने कृष्णो रक्षतु नो जगत्त्रयगुरुः कृष्णं नमस्याम्यहम् कृष्णेनामरशत्रवो विनिहताः कृष्णाय तस्मै नमः कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम् कृष्णे तिष्ठति सर्वमेतदखिलं हे कृष्ण रक्षस्व माम् तत्त्वं प्रसीद भगवन् कुरु मय्यनाथे विष्णो कृपां परमकारुणिकः किल त्वं संसारसागरनिमग्नमनन्तदीन मुद्धर्तुमर्हसि हरे पुरुषोत्तमोऽसि नमामि नारायणपादपङ्कजं करोमि नारायणपूजनं सदा वदामि नारायणनामनिर्मलं स्मरामि नारायणतत्त्वमव्ययम् श्रीनाथनारायणवासुदेव श्रीकृष्णभक्तप्रियचक्रपाणे श्रीपद्मनाभाच्युतकैटभारे श्रीरामपद्माक्ष हरे मुरारे अनन्तवैकुण्ठमुकुन्दकृष्ण गोविन्ददामोदरमाधवेति वक्तुं समर्थोऽपि न वक्ति कश्चि दहो जनानां व्यसनाभिमुख्यं ध्यायन्ति ये विष्णुमनन्तमव्ययम् हृत्पद्ममध्ये सततं व्यवस्थितं समाहितानां सतताभयप्रदं ते यान्ति सिद्धिं परमां च वैष्णवीं क्षीरसागरतरङ्गशीकरा सारतारकितचारुमूर्तये भोगिभोगशयनीयशायिने माधवाय मधुविद्विषे नमः यस्य प्रियौ श्रुतिधरौ कविलोकवीरौ मित्रे द्विजन्मवरपद्मशरावभूतां तेनाम्बुजाक्षचरणाम्बुजषट्पदेन राज्ञा कृता कृतिरियं कुलशेखरेण